नमस्कारः। इतः पूर्वपाठेषु पाठ्यक्रमे निर्धारितानां भ्वादिगणस्य भू, पठ्, पच्, सेव् इत्येतेषां चतुर्णां धातूनाम् अदादिगणस्य अद्, अस्, हन् धातूनां जुहोत्यादिगणस्य हु धातोः, दिवादिगणस्य दिव् धातोः, स्वादिगणस्य सु धातोः, तुदादिगणस्य तुद् धातोः, रुधादिगणस्य रुद् धातोः, तनादिगणस्य तन् धातोश्च रूपाणि भवन्तः ज्ञातवन्तः। अस्मिन् सप्तमे पाठे तनादिगणस्य क्रीधातोः, क्रियादिगणस्य क्रीधातोः, चुरादिगणस्य चुर्धातोश्च रूपाणि ज्ञास्यन्ति। तथा हि डुक्रीयकरणे अर्थात् क्रीधातुः तनादिगणीयः वर्तते। अयं धातुः सकर्मकः, करणार्थकः, उभयपदी च वर्तते। पूर्वं तावत् अस्य धातोः परस्मैपदरूपाणि सर्वेष्वपि लडादिलकारेषु क्रमशः भवन्तः पश्यन्तु। लट् लकारः पूर्वमपि प्रोक्तं मया यत् लट् लकारः इत्यत्र सन्धौ कृते सति लड् लकारः इति रूपं स्यात्, किन्तु बोधसौकर्याय सन्धिम् अकृत्वा लट् लकारः इति उच्यते। वस्तुतः लड् लकारः इति रूपं साधु भवेत्। एवम् अग्रेपि बोध्यम्। अस्तु, लटि लकारे रूपाणि पश्यन्तु भवन्तः। करोति, कुरुतः, कुर्वन्ति, करोषि, कुरुथः, कुरुथा, करोमि, कुर्वः, कुर्मः। लिटि लकारे चकार, चक्रतुः, चक्रुः, चकर्थ, चक्रथुः, चक्र, चकार अथवा चकर, चक्रिव, चक्रिम। लुटि लकारे कर्ता, कर्तारौ, कर्तारः, कर्तासि, कर्तास्थः, कर्तास्थ, कर्तास्मि, कर्तास्वः, कर्तास्मः। लिट् लकारे रूपाणि पश्यन्तु। करिष्यति, करिष्यतः, करिष्यन्ति, करिष्यसि, करिष्यथः, करिष्यथ, करिष्यामि, करिष्यावः, करिष्यामः। लोटि लकारे करोतु, कुरुतां, कुर्वन्तु, कुरु, कुरुतं, कुरुत, करवाणि, करवाव, करवाम। आशीर्विवक्षायां प्रथमपुरुषैकवचने मध्यमपुरुषैकवचने च कुरुतात् इत्यपि रूपं भवति। लङ् लकारे अकरोत्, अकुरुताम्, अकुर्वन्, अकरोः, अकुरुतम्, अकुरुत, अकरवम्, अकुर्व, अकुर्म। क्रीधातोः विधिलिङ् लकारे रूपाणि भवन्तः पश्यन्तु। कुर्यात्, कुर्यातां, कुर्युः, कुर्याः, कुर्यातं, कुर्यात, कुर्यां, कुर्याव, कुर्याम। अस्य धातोः आशीर्लिङ् लकारे रूपाणि पश्यन्तु। क्रियात्, क्रियास्तां, क्रियासुः, क्रियाः, क्रियास्तं, क्रियास्त, क्रियासं, क्रियास्व, क्रियास्म। लुङ् लकारे अकार्षीत्, अकार्ष्टाम्, अकार्षुः, अकार्षीः, अकार्ष्टम्, अकार्ष्ट, अकार्षम्, अकार्ष्व, अकार्ष्म। अस्य धातोः लृङ् लकारे रूपाणि पश्यन्तु। अकरिष्यत्, अकरिष्यताम्, अकरिष्यन्, अकरिष्यः, अकरिष्यतम्, अकरिष्यत, अकरिष्यम्, अकरिष्याव, अकरिष्याम। इत्थं भवन्तः क्रीधातोः परस्मैपदरूपाणि दृष्टवन्तः। इदानीम् आत्मनेपदरूपाणि पश्यन्तु। सर्वेषु लकारेषु क्रमशः रूपाणि प्रस्तूयन्ते। लटि कुरुते, कुर्वाते, कुर्वते, कुरुषे, कुर्वाथे, कुरुध्वे, कुर्बे, कुर्वहे, कुर्महे। लिटि चक्रे, चक्राते, चक्रिरे, चक्रिषे, चक्राथे, चक्रिध्वे, चक्रे, चक्रीवहे, चक्रीमहे। लुटि कर्ता, कर्तारौ, कर्तारः, कर्तासे, कर्तासाथे, कर्ताध्वे, कर्ताहे, कर्तास्वहे, कर्तास्महे। लिटि लकारे करिष्यते, करिष्येते, करिष्यन्ते, करिष्यसे, करिष्येथे, करिष्यध्वे, करिष्ये, करिष्यावहे, करिष्यामहे। लोटि
कुरुतां कुर्वातां कुर्वतां कुरुष्व कुर्वाथां कुरुध्वं करवै करवावहै करवामहै। लङ् लकारे अकुरुत अकुर्वाताम् अकुर्वत अकुरुथः अकुर्वाथाम् अकुरुध्वम् अकुर्वी अकुर्वहि अकुर्महि। विधिलिङ् लकारे रूपाणि पश्यन्तु। कुर्वीत कुर्वीयातां कुर्वीरन् कुर्वीथाः कुर्वीयाथां कुर्वीध्वं कुर्वीय कुर्वीवहि कुर्वीमहि। आश्रयलिङ् लकारे रूपाणि भवन्ति। कृषिष्ट कृषीयास्तां कृषीरन् कृषिष्ठाः कृषीयास्थां कृषिध्वं कृषीय कृषीवहि कृषीमहि। लुङ् लकारे रूपाणि भवन्ति। अकृत अकृशाताम् अकृशत अकृथाः अकृशाथाम् अकृध्वम् अकृषि अकृष्वहि अकृष्महि। क्रीधातोः लृङ् लकारे रूपाणि पश्यन्तु। अकरिष्यत अकरिष्येताम् अकरिष्यन्त अकरिष्यथाः अकरिष्येथाम् अकरिष्यध्वम् अकरिष्ये अकरिष्यावहि अकरिष्यामहि। इत्थं भवन्तः क्रीधातोः कर्तरि प्रश्नेपदरूपाणि आत्मनेपदरूपाणि च ज्ञातवन्तः। इदानीं क्रीधातोः कर्मणि भावे च अर्थात् कर्मवाच्ये भाववाच्ये च यानि रूपाणि भवन्ति तेषां ज्ञानं करिष्यन्ति। अत्र एकैकं रूपं मया प्रदर्श्यते। लटि क्रियते क्रियेते क्रियन्ते क्रियसे क्रियेथे क्रियध्वे क्रिये क्रियावहे क्रियामहे। एवमेव भवद्भिः अभ्यासः कर्तव्यः सर्वेषामपि रूपाणां। लिटि क्रीधातोः रूपाणि भवन्ति। चक्रे चक्राते चक्रिरे चक्रिषे चक्राथे चक्रिध्वे चक्रे चक्रिवहे चक्रिमहे। लुटि लकारे कर्ता कर्तारौ कर्तारः कर्तासे कर्तासाथे कर्ताध्वे कर्ताहे कर्तास्वहे कर्तास्महे। अस्य द्वितीयं रूपं भवति। कारिता कारितारौ कारितारः कारितासे कारितासाथे कारिताध्वे कारिताहे कारितास्वहे कारितास्महे। लिटि लकारे करिष्यते करिष्येते करिष्यन्ते करिष्यसे करिष्येथे करिष्यध्वे करिष्ये करिष्यावहे करिष्यामहे। अस्य पुनः द्वितीयं रूपं भवति। कारिष्यते कारिष्येते कारिष्यन्ते कारिष्यसे कारिष्येथे कारिष्यध्वे कारिष्ये कारिष्यावहे कारिष्यामहे। लोटि क्रियतां क्रियेतां क्रियन्तां क्रियस्व क्रियेथां क्रियध्वं क्रियै क्रियावहै क्रियामहै। लङ् लकारे अक्रियत अक्रियेताम् अक्रियन्त अक्रियथाः अक्रियेथाम् अक्रियध्वम् अक्रिये अक्रियावहि अक्रियामहि। विधिलिङ् लकारे रूपं भवति। क्रियेत क्रियेयातां क्रियेरन् क्रियेथाः क्रियेयाथां क्रियेध्वं क्रियेय क्रियेवहि क्रियेमहि। आश्रिलिङ् लकारे कृषिष्ट कृषीयास्तां कृषीरन् कृषिष्ठाः कृषीयास्थां कृषिध्वं कृषिष्ट कृषीयास्तां कृषीरन् कृषिष्ठाः कृषीयास्थां कृषिध्वं कृषीय कृषीवहि कृषीमहि। द्वितीयं रूपं कारिशिष्ट कारिशीयास्तां कारिशीरन् कारिशीष्ठाः कारिशीयास्थां कारिशीध्वं कारिशीय कारिशीवहि कारिशीमहि। लुङ् लकारे अकारि अकारिशाताम् अकारिशत अकारिष्ठाः अकारिशाथाम् अकारिध्वम् अकारिषि अकारिष्वहि अकारिष्महि। द्वितीयं रूपं भवति। अकारि अकृशाताम् अकृशत अकृष्ठाः अकृशाथाम् अकृध्वम् अकृषि अकृष्वहि अकृष्महि। लृङ् लकारे कर्मणि भावे वा धातोः अस्य रूपाणि भवन्ति। अकरिष्यत अकरिष्येताम् अकरिष्यन्त अकरिष्यथाः अकरिष्येथाम् अकरिष्यध्वम् अकरिष्ये अकरिष्यावहि अकरिष्यामहि।
द्वितीयं रूपं भवति अस्मिन्नेव लकारे अकारिष्यत अकारिष्येताम् अकारिष्यन्त अकारिष्यथाः अकारिष्येथाम् अकारिष्यध्वम् अकारिष्ये अकारिष्यावहि अकारिष्यामहि इति एतेषाम् अभ्यासः कर्तव्यः। अतः परं डुक्रीय द्रव्य विनिमये अर्थात क्रियादिगणस्य आदिमः प्रथम एष धातुः वर्तते क्री धातुः। अयं द्रव्य विनिमयार्थकः सकर्मकः अनीट् उभयपदी च वर्तते। पूर्वं प्रस्मयपदरूपाणि अस्य धातोः क्रमशः सर्वेष्वपि लकारेषु भवन्तः पश्यन्तु। लटिलकारे क्रीणाति क्रीणीतः क्रीडन्ति, क्रीणासि क्रीणीथः क्रीडीथ, क्रीणामि क्रीडीवः क्रीडीमः। लिट्लकारे चिक्राय चिक्रियतुः चिक्रियुः, चिक्रयिथ अथवा चिक्रेथ, चिक्रियथुः चिक्रिय, चिक्राय अथवा चिक्रय, चिक्रीव चिक्रीम। लुटिलकारे अस्य धातोः रूपाणि भवन्ति क्रेता क्रेतारौ क्रेतारः, क्रेतासि क्रेतास्थः क्रेतास्थ, क्रेतास्मि क्रेतास्वः क्रेतास्मः। लिटिलकारे रूपाणि भवन्ति क्रेष्यति क्रेष्यतः क्रेष्यन्ति, क्रेष्यसि क्रेष्यथः क्रेष्यथ, क्रेष्यामि क्रेष्यावः क्रेष्यामः। लोटिलकारे क्रीणातु क्रीडीतां क्रीडन्तु, क्रीडीः क्रीडीतं क्रीडीत, क्रीडानि क्रीडाव क्रीडाम। आशीर्विवक्षायां प्रथमपुरुषैकवचने मध्यमपुरुषैकवचने च क्रीडितात् क्रीडितात् इत्यपि रूपद्वयं बोध्यं। लङ्लकारे अस्य धातोः रूपाणि भवन्ति अक्रीडीत् अक्रीडीताम् अक्रीडन्, अक्रीडाः अक्रीडीतम् अक्रीडीत, अक्रीणाम् अक्रीडीव अक्रीडीम। विधिलिङ्गलकारे क्रीडीयात् क्रीडीयातां क्रीडीयुः, क्रीडीयाः क्रीडीयातं क्रीडीयात, क्रीडीयां क्रीडीयाव क्रीडीयाम। आश्रयलिङ्गलकारे रूपाणि भवन्ति क्रियात् क्रियास्तां क्रियासुः, क्रियाः क्रियास्तं क्रियास्त, क्रियासं क्रियास्व क्रियास्म। लुङ्लकारे अक्रैषीत् अक्रैष्टाम् अक्रैषुः, अक्रैषीः अक्रैष्टम् अक्रैष्ट, अक्रैषम् अक्रैष्व अक्रैष्म। लिङ्लकारे रूपाणि भवन्ति अक्रेष्यत् अक्रेष्यताम् अक्रेष्यन्, अक्रेष्यः अक्रेष्यतम् अक्रेष्यत, अक्रेष्यम् अक्रेष्याव अक्रेष्याम। इत्थं भवन्तः प्रस्मैपदरूपाणि दृष्टवन्तः ज्ञातवन्तः। इदानीम् अस्यैव धातोः आत्मनेपदरूपाणि सर्वेष्वपि लकारेषु क्रमशः पश्यन्तु। लटिलकारे क्रीडीते क्रीडाते क्रीडते, क्रीडीषे क्रीडाथे क्रीडिध्वे, क्रीडे क्रीडीवहे क्रीडीमहे। लिटि चिक्रिये चिक्रियाते चिक्रीरे, चिक्रीयिषे चिक्रियाथे चिक्रीयिध्वे चिक्रीयिध्वे, चिक्रिये चिक्रीयिवहे चिक्रीयिमहे। लुटिलकारे अस्य धातोः रूपाणि भवन्ति क्रेता क्रेतारौ क्रेतारः, क्रेतासे क्रेतासाथे क्रेताध्वे, क्रेताहे क्रेतास्वहे क्रेतास्महे। लिटिलकारे क्रेष्यते क्रेष्येते क्रेष्यन्ते, क्रेष्यसे क्रेष्येथे क्रेष्यध्वे, क्रेष्ये क्रेष्यावहे क्रेष्यामहे। लोटि क्रीडीतां क्रीडातां क्रीडतां, क्रीडीष्व क्रीडाथां क्रीडिध्वं, क्रीडै क्रीडावहै क्रीडामहै। लङ्लकारे अस्य धातोः रूपाणि भवन्ति अक्रीडीत अक्रीडाताम् अक्रीडत, अक्रीडीथाः अक्रीडाथाम् अक्रीडिध्वम्,
अक्रीणि अक्रीणीवहि अक्रीडीमहि। अस्य धातोः विधिलिङ्गलकारे रूपाणि भवन्ति क्रीडीत क्रीडीयातां क्रीडीरन् क्रीडीथाः क्रीडीयाथां क्रीडीध्वं क्रीडीय क्रीडीवहि क्रीडीमहि। श्रीलिङ्गलकारे अस्य रूपाणि भवन्ति क्रेशिष्ट क्रेशीयास्तां क्रेशीरन् क्रेशिष्ठाः क्रेशीयास्थां क्रेशीध्वं क्रेशीय क्रेशीवहि क्रेशीमहि। लुङ्लकारे अस्य धातोः रूपाणि भवन्ति अक्रेष्ट अक्रेशाताम् अक्रेशत अक्रेष्ठाः अक्रेशाथाम् अक्रेढ्वम् अक्रेशि अक्रेष्वहि अक्रेष्महि। लृङ्लकारे अक्रेष्यत अक्रेष्येताम् अक्रेष्यन्त अक्रेष्यथाः अक्रेष्येथाम् अक्रेष्यध्वम् अक्रेष्ये अक्रेष्यावहि अक्रेष्यामहि। इत्थं भवन्तः अस्य धातोः कर्तृवाच्ये अर्थात् कर्तरि यानि रूपाणि भवन्ति तानि सर्वाणि अपि भवन्तः ज्ञातवन्तः। इदानीम् अस्य धातोः कर्मणि भावे च अर्थात् कर्मवाच्ये भाववाच्ये यानि रूपाणि भवन्ति तेषां निदर्शनम् अत्र अस्माभिः कार्यते। ध्यानं दातव्यं। लटि क्रियते क्रियेते क्रियन्ते क्रियसे क्रियेथे क्रियध्वे क्रिये क्रियावहे क्रियामहे। लिटि चिक्रिये चिक्रियाते चिक्रीरे चिक्रीषे चिक्रियाथे चिक्रीध्वे चिक्रिये चिक्रीवहे चिक्रीमहे। लुटि क्रेता क्रेतारौ क्रेतारः क्रेतासे क्रेतासाथे क्रेताध्वे क्रेताहे क्रेतास्वहे क्रेतास्महे। अथवा द्वितीयं रूपं भवति क्रायिता क्रायितारौ क्रायितारः क्रायितासे क्रायितासाथे क्रायिताध्वे क्रायिताहे क्रायितास्वहे क्रायितास्महे। लृटि क्रेष्यते क्रेष्येते क्रेष्यन्ते क्रेष्यसे क्रेष्येथे क्रेष्यध्वे क्रेष्ये क्रेष्यावहे क्रेष्यामहे। अथवा द्वितीयं रूपं भवति अस्य क्रायिष्यते क्रायिष्येते क्रायिष्यन्ते क्रायिष्यसे क्रायिष्येथे क्रायिष्यध्वे क्रायिष्ये क्रायिष्यावहे क्रायिष्यामहे। लोटि क्रियतां क्रियेतां क्रियन्तां क्रियस्व क्रियेथां क्रियध्वं क्रियै क्रियावहै क्रियामहै। लङि अक्रियत अक्रियेताम् अक्रियन्त अक्रियथाः अक्रियेथाम् अक्रियध्वम् अक्रिये अक्रियावहै अक्रियामहै। विधिलिङ्गलकारे क्रियेत क्रियेयातां क्रियेरन् क्रियेथाः क्रियेयाथां क्रियेध्वं क्रियेय क्रियेवहि क्रियेमहि। आश्रलिङ्गि क्रेशिष्ट क्रेशीयास्तां क्रेशीरन् क्रेशिष्ठाः क्रेशीयास्थां क्रेशीध्वं क्रेशीय क्रेशीवहि क्रेशीमहि। अथवा क्रायिशिष्ट क्रायिशीयास्तां क्रायिशीरन् क्रायिशिष्ठाः क्रायिशीयास्थां क्रायिशीध्वं क्रायिशीय क्रायिशीवहि क्रायिशीमहि। लुङि लकारे अक्रायि अक्रायिषाताम् अक्रायिषत अक्रायिष्ठाः अक्रायिषाथाम् अक्रायिध्वम् अथवा अक्रायिध्वम् अक्रायिषि अक्रायिष्वहि अक्रायिष्महि। अथवा अस्य द्वितीयं रूपं भवति अक्रायि अक्रेशाताम् अक्रेशत अक्रेष्ठाः अक्रेशाथाम् अक्रेढ्वम् अक्रेशि अक्रेष्वहि अक्रेष्महि इति। लृङ्लकारे अक्रेष्यत अक्रेष्येताम् अक्रेष्यन्त अक्रेष्यथाः अक्रेष्येथाम् अक्रेष्यध्वम् अक्रेष्ये अक्रेष्यावहि अक्रेष्यामहि। अथवा द्वितीयं रूपम् अस्य भवति अक्रायिष्यत अक्रायिष्येताम् अक्रायिष्यन्त अक्रायिष्यथाः अक्रायिष्येथाम् अक्रायिष्यध्वम् अक्रायिष्ये अक्रायिष्यावहि अक्रायिष्यामहि। इत्थम् अस्य धातोः
भावे कर्मणि च रूपाणि भवन्ति। एतेषाम् अभ्यासः भवद्भिः सम्यक् कर्तव्यः। इदानीं चूर् धातोः रूपाणि पश्यामः। तत्र चूरस्तेये अर्थात् अयं धातुः चुरादिगणस्य आदिमः चुरार्थकः सकर्मकः सेट् च वर्तते। अस्य प्रस्मैपदरूपाणि भवन्तः सर्वेष्वपि लकारेषु क्रमशः पश्यन्तु। लटि चोरयति चोरयतः चोरयन्ति, चोरयसि चोरयथः चोरयथ, चोरयामि चोरयावः चोरयामः। लिटि चोरयामास चोरयामासतुः चोरयामासुः, चोरयामासीथ चोरयामासथुः चोरयामास, चोरयामास चोरयामासीव चोरयामासीम। अथवा चोरयां बभूव चोरयां बभूवतुः चोरयां बभूवुः, चोरयां बभूविथ चोरयां बभूवथुः चोरयां बभूव, चोरयां बभूव चोरयां बभूविव चोरयां बभूविम। अथवा चोरयांचकार चोरयांचक्रतुः चोरयांचक्रुः, चोरयांचकर्थ चोरयांचक्रतुः चोरयांचक्र, चोरयांचकार अथवा चोरयांचकर चोरयांचक्रिव चोरयांचक्रिम। इत्थं रूपाणि भवन्ति। लुट् लकारे इदानीं रूपाणि पश्यन्तु। अस धातोः लुटि लकारे चोरयिता चोरयितारौ चोरयितारः, चोरयितासि चोरयितास्थः चोरयितास्थ, चोरयितास्मि चोरयितास्वः चोरयितास्मः इति। लृट् लकारे चोरयिष्यति चोरयिष्यतः चोरयिष्यन्ति, चोरयिष्यसि चोरयिष्यथः चोरयिष्यथ, चोरयिष्यामि चोरयिष्यावः चोरयिष्यामः। लोटि चोरयतु चोरयतां चोरयन्तु, चोरय चोरयतं चोरयत, चोरयाणि चोरयाव चोरयाम। आशीर्विवक्षायां चोरयतात् प्रथम पुरुषस्य एकवचने भवति, एवमेव मध्यम पुरुषस्य एकवचनेपि चोरयतात् इति रूपं भवति आशीर्विवक्षायाम्। अस्तु, लङ्लकारे रूपाणि पश्यन्तु। अचोरयत् अचोरयताम् अचोरयन्, अचोरयः अचोरयतम् अचोरयत, अचोरयम् अचोरयाव अचोरयाम। विधिलिङ्लकारे रूपाणि भवन्ति। चोरयेत् चोरयेतां चोरयेयुः, चोरयेः चोरयेतं चोरयेत, चोरयेयं चोरयेव चोरयेम। आश्रयलिङ्लकारे रूपाणि पश्यन्तु। चोर्यात् चोर्यास्तां चोर्यासुः, चोर्याः चोर्यास्तं चोर्यास्त, चोर्यासं चोर्यास्व चोर्यास्म। लुङ्लकारे अस्य धातोः रूपाणि भवन्ति। अचूचुरत् अचूचुरताम् अचूचुरन्, अचूचुरः अचूचुरतम् अचूचुरत, अचूचुरम् अचूचुराव अचूचुराम। लृङ्लकारे अचोरयिष्यत् अचोरयिष्यताम् अचोरयिष्यन्, अचोरयिष्यः अचोरयिष्यतम् अचोरयिष्यत, अचोरयिष्यम् अचोरयिष्याव अचोरयिष्याम। इत्थं भवन्तः अस्य धातोः प्रस्मैपदरूपाणि दृष्टवन्तः ज्ञातवन्तः। इदानीम् आत्मनेपदरूपाणि अपि अस्माभिः अत्र प्रस्तूयन्ते। भवन्तः क्रमशः सर्वेषु लकारेषु अस्य धातोः आत्मनेपदरूपाणि पश्यन्तु। तत्र लटि चोरयते चोरयेते चोरयन्ते, चोरयसे चोरयेथे चोरयध्वे, चोरये चोरयावहे चोरयामहे। लिटि चोरयांचक्रे चोरयांचक्राते चोरयांचक्रिरे, चोरयांचक्रिषे चोरयांचक्राथे चोरयांचक्रिध्वे, चोरयांचक्रे चोरयांचक्रिवहे चोरयांचक्रिमहे। अथवा चोरयां बभूव चोरयां बभूवतुः चोरयां बभूवुः, चोरयां बभूविथ चोरयां बभूवथुः चोरयां बभूव, चोरयां बभूव चोरयां बभूविव चोरयां बभूविम।
अथवा चोरयामास चोरयामासतुः चोरयामासुः, चोरयामासीथ चोरयामासथुः चोरयामास, चोरयामास चोरयामासीव चोरयामासीव इत्यपि रूपाणि भवन्ति। लुटि चोरयिता चोरयितारौ चोरयितारः, चोरयितासे चोरयितासाथे चोरयिताद्वे, चोरयिताहे चोरयितास्वहे चोरयितास्महे। लृटि चोरयिष्यते चोरयिष्येते चोरयिष्यन्ते, चोरयिष्यसे चोरयिष्येथे चोरयिष्यद्वे, चोरयिष्ये चोरयिष्यावहे चोरयिष्यामहे। लोटि चोरयतां चोरयेतां चोरयन्तां, चोरयस्व चोरयेथां चोरयध्वं, चोरयै चोरयावहै चोरयामहै। लङ्लकारे अचोरयत अचोरयेताम् अचोरयन्त, अचोरयथाः अचोरयेथाम् अचोरयध्वम्, अचोरये अचोरयावहै अचोरयामहै। विधिलिङ्लकारे रूपाणि भवन्ति। चोरयेत चोरयेयातां चोरयेरन्, चोरयेथाः चोरयेयाथां चोरयेध्वं, चोरयेय चोरयेवहि चोरयेमहि। आशीर्लिङ्लकारे रूपाणि भवन्ति। चोरयिषीष्ट चोरयिषीयास्तां चोरयिषीरन्, चोरयिषीष्ठाः चोरयिषीयास्थां चोरयिषीढ्वं, चोरयिषीय चोरयिषीवहि चोरयिषीमहि इति। लुङ्लकारे स्वरूपाणि भवन्ति। अचूचुरत अचूचुरेताम् अचूचुरन्त, अचूचुरथाः अचूचुरेथाम् अचूचुरध्वम्, अचूचुरे अचूचुरावहि अचूचुरामहि। लृङ्लकारे अचोरयिष्यत अचोरयिष्येताम् अचोरयिष्यन्त, अचोरयिष्यथाः अचोरयिष्येथाम् अचोरयिष्यध्वम्, अचोरयिष्ये अचोरयिष्यावहि अचोरयिष्यामहि। इत्थं भवन्तः अस्य धातोः कर्तृवाच्ये अर्थात् कर्तरि रूपाणि ज्ञातवन्तः। कर्मणि भावे च अस्य रूपाणि कानि भवन्ति अत्र अस्माभिः निदर्शनं विधीयते। अत्र क्रमशः पश्यन्तु। अस्य कर्मणि भावे वा रूपाणि भवन्ति। तत्र लटि चोर्यते चोर्येते चोर्यन्ते, चोर्यसे चोर्येथे चोर्यध्वे, चोर्ये चोर्यावहे चोर्यामहे। लिटि चोर्याञ्चक्रे चोर्याञ्चक्राते चोर्याञ्चक्रिरे, चोर्याञ्चक्रिषे चोर्याञ्चक्राथे चोर्याञ्चक्रिढ्वे, चोर्याञ्चक्रे चोर्याञ्चक्रीवहे चोर्याञ्चक्रीमहे। अथवा चोर्यां बभूवे चोर्यां बभूवाते चोर्यां बभूविरे, चोर्यां बभूविषे चोर्यां बभूवाथे चोर्यां बभूविद्वे, चोर्यां बभूवे चोर्यां बभूविवहे चोर्यां बभूविमहे। अथवा चोर्यामासे चोर्यामासाते चोर्यामासिरे, चोर्यामासिथे चोर्यामासाथे चोर्यामासिद्वे, चोर्यामासे चोर्यामासीवहे चोर्यामासीमहे इति रूपाणि भवन्ति। लुटि चोरयिता चोरयितारौ चोरयितारः, चोरयितासे चोरयितासाथे चोरयिताद्वे, चोरयिताहे चोरयितास्वहे चोरयितास्महे। अथवा चोरिता चोरितारौ चोरितारः, चोरितासे चोरितासाथे चोरिताद्वे, चोरिताहे चोरितास्वहे चोरितास्महे इति। लृटि चोरयिष्यते चोरयिष्येते चोरयिष्यन्ते, चोरयिष्यसे चोरयिष्येथे चोरयिष्यद्वे, चोरयिष्ये चोरयिष्यावहे चोरयिष्यामहे। अथवा चोरिष्यते चोरिष्येते चोरिष्यन्ते, चोरिष्यसे चोरिष्येथे चोरिष्यद्वे, चोरिष्ये चोरिष्यावहे चोरिष्यामहे। लोटि चोर्यतां चोर्येतां चोर्यन्तां, चोर्यस्व चोर्येथां चोर्यध्वं, चोर्यै चोर्यावहै चोर्यामहै। लङि अचोर्यत अचोर्येताम् अचोर्यन्त, अचोर्यथाः अचोर्येथाम् अचोर्यध्वम्, अचोर्ये अचोर्यावहै अचोर्यामहै। विधिलिङि
चोर्येत चोर्येयातां चोर्येरन् चोर्येथाः चोर्येयाथां चोर्येध्वं चोर्येय चोर्येवहि चोर्येमहि। आशीर्लिंगी चोरैशिष्ट चोरैशीयास्तां चोरैशीरन् चोरैशिष्ठाः चोरैशीयास्थां चोरैशीध्वं चोरैशीय चोरैशीवहि चोरैशीमहि। अथवा चोरिशिष्ट चोरिशीयास्तां चोरिशीरन् चोरिशिष्ठाः चोरिशीयास्थां चोरिशीध्वं चोरिशीय चोरिशीवहि चोरिशीमहि। लुङि अचोरि अचोरिषाताम् अचोरिषत अचोरिष्ठाः अचोरिषाथाम् अचोरिध्वम् अचोरिषि अचोरिष्वहि अचोरिष्महि। अथवा अचोरि अचोरैषाताम् अचोरैषत अचोरैष्ठाः अचोरैषाथाम् अचोरैध्वम् अचोरैषि अचोरैष्वहि अचोरैष्महि। लृङ् लकारे अचोरैष्यत अचोरैष्येताम् अचोरैष्यन्त अचोरैष्यथाः अचोरैष्येथाम् अचोरैष्यध्वम् अचोरैष्ये अचोरैष्यावहि अचोरैष्यामहि। अथवा अचोरिष्यत अचोरिष्येताम् अचोरिष्यन्त अचोरिष्यथाः अचोरिष्येथाम् अचोरिष्यध्वम् अचोरिष्ये अचोरिष्यावहि अचोरिष्यामहि। उपसंहारः। अस्मिन् पाठे भवन्तः तनादिगणस्य क्रीधातोः क्रियादिगणस्य क्रीधातोः चुरादिगणस्य चुर्धातोश्च रूपाणि ज्ञातवन्तः। तत्र एते त्रयोऽपि धातव उभयपदिनः सन्ति। एतेषाम् अर्थाः अपि भवद्भिः ज्ञाताः। इत्थं निर्धारित पाठ्यक्रमानुसारं शब्दरूपाणि अर्थात् सुबन्तपदानि धातुरूपाणि अर्थात् तिङन्तपदानि च भवद्भिः ज्ञातानि। अतः पुनः पुनः एतेषाम् अभ्यासं कृत्वा वाक्यनिर्माणं सम्भाषणादिकं च भवन्तः कुर्वन्तु। अत्र अस्माभिः एतावदेव उक्त्वा विरम्यते। धन्यवादः।